वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। अभिवादनं दर्शकाः। अचिरमेव अनुष्ठितं गणेशोत्सवम् आलक्ष्य आदिविनायकस्तुतिसपर्यामुखायाः वार्तावल्याः अभिनवेस्मिन् अङ्के भवतां समेषां स्वागतं विधत्तः अयं ऋषिराजपाठकः। इयमहं च रेखासिंहः। अये सद्यः प्रवर्तमानं गणेशोत्सवम् अभिलक्ष्य गणपतिस्तु स्तुतः, परम् आमोदोऽयं द्विगुणीकृतः गणेशचतुर्थीदिने एव समापतितेन शिक्षकदिवसेनापि। अज्ञानतमोपवारिण्याः विद्यायाः महत्त्वं लक्षयति अयं दिवसः शिक्षा दीक्षा दक्ष शिक्षकमुखेन। अये किं तया विद्यया नया कण्ठस्था, मन्ये अमुमेव विद्या महिमानं पुरस्कुरुते अद्यतन सुभाषितवचनम्। पुस्तकस्थातु या विद्या परहस्तगतं धनं कार्यकाले समुत्पन्ने न सा विद्या न तद्धनम्। पुस्तक में रखी विद्या तथा दूसरे के हाथ में गया धन, ये दोनों ही जरूरत पड़ने पर हमारे किसी भी काम नहीं आते। Knowledge confined to books and wealth that has changed hands, both of them are of no use in times of need. विद्यार्जनेन ज्ञानमधिगम्यते, सममेव नवीनतमज्ञानप्राप्तये मुख्यस्रोतोऽस्ति नानाविधवार्तानाम् अधिगमः। प्रधानमंत्री नरेंद्र मोदी चतुर्दशम आसियान भारत शिखर सम्मेलनं सम्बोधयन् आतंकवादं धार्मिक दुराग्रहं च जगति तर्जनारूपम् अवर्णयत्। अनन्तरं श्री मोदी अमेरिका राष्ट्रपतिना बराक ओबामा वर्येण सह द्विपाक्षिकोपवेशनं व्यदधात्। श्री नरेंद्र मोदी चीनस्य झांगू नगरे ब्रिक्स संघटनस्य नेतॄन् सम्बोधयन् वैश्विक आर्थिक विकासं विवर्धयितुं रचनात्मक परिष्कारस्य कार्यसूचीं प्रस्तुतवान्। गीतां समेत्य 10 प्राचीन भारतीय ग्रन्थानां चीनी भाषया अनुवादकं प्रोफेसर वांग वर्यम् असौ अमिलत्। संयुक्त राष्ट्र घोषणापत्रं संस्कृतेन अनुदितं। संयुक्त राष्ट्र संघे भारतस्य स्थायी प्रतिनिधि सैयद अकबरुद्दीनः ट्वीट सन्देशद्वारा अखिल भारतीय संस्कृत परिषदः सचिवाय डॉक्टर जितेन्द्र कुमार त्रिपाठी वर्याय तस्य प्रयासाय धन्यवादं व्याहरत्। भारत रत्न मदर टेरेसायै वेटिकन सिटी नगरे संत पदवी उपायनीकृता। एकस्मिन् भव्य समारोहे पोप फ्रांसिस द्वारा मदर टेरेसा संत घोषिता। इसरो इति भारतीय अंतरिक्ष अनुसंधान संघटनेन इनसैट 3DR इत्याख्यः आधुनिकोपग्रहः श्रीहरिकोटायाः सतीश धवन अंतरिक्ष केन्द्रात् प्रक्षेपितः। प्रक्षेपणमिदं स्वदेशे निर्मितस्य GSLV रॉकेट् यानस्य प्रथमम् अभियानम् अवर्तत। ऊर्जित पटेलः भारतीय रिजर्व बैंकस्य 24 अधिशासकः नियुक्तः। श्री पटेलः प्रथितः अर्थशास्त्री वर्तते। डॉक्टर इंदिरा बालचंद्रन द्वारा लिखितस्य गायत्री मंत्र सर्ववेदसार इत्याख्य पुस्तकस्य लोकार्पणं राज्यसभा सांसदेन डॉक्टर कर्णसिंहेन संस्कृत विदुषा सत्यव्रत शास्त्रिणा च नवदिल्ल्यां विहितम्। अस्मिन् कार्यक्रमे गायत्री मंत्रस्य वैश्विक तथ्यविषये परिचर्चा अनुष्ठिता। नवदिल्ल्यां राष्ट्रीय नाट्यविद्यालये मृच्छकटिकम् इति प्रकरणस्य प्रस्तुतिः विहिता। अस्य निर्देशनं शान्तनु वसुवर्येण कृतम्। श्लिष्टा क्रिया कस्यचिदात्मसंस्था संक्रान्तिरन्यस्य विशेषयुक्ता यस्योभयं साधु सशिक्षकाणां धुरि प्रतिष्ठापयितव्य एव। अहो एवं विधमेव शिक्षक महत्वं प्रस्तौति एतत् शिक्षक दिवसीय विवरणम्। भारतस्य भूतपूर्व राष्ट्रपतेः डॉक्टर सर्वपल्ली राधाकृष्णन् वर्यस्य जयन्त्युपलक्ष्ये असंख्यच्छात्राणां नवजीवनप्रदायकेभ्यः शिक्षकेभ्यः श्रद्धासुमनांसि समर्पयितुं सितम्बर मासस्य 5मे दिनाङ्के शिक्षकदिवसः आमान्यते। शिक्षकदिवसावसरे नवदिल्ल्यां मानवसंसाधनविकासमन्त्रालयेन राष्ट्रियशिक्षकपुरस्काराः वितरिताः।
आहत्य 440 शिक्षकेभ्यो राष्ट्रपतिना श्री प्रणब मुखर्जी वर्येण इमे पुरस्काराः प्रदत्ताः, यत्र च अशेषदेशात् 17 संस्कृताध्यापकाः पुरस्कारेणानेन बहुमानिताः। सभ्यसमाजस्य निर्माणविषये शिक्षकाणाम् अनुपमेयं योगदानं सन्दृभ्य राष्ट्रपतिः निजोद्बोधने प्रत्यपादयत् यत् Three aspects of it are very important to my mind. Satyang vada, dharmang chara, swadhyayatma pramodaho. आचार्य देवो भव इदम् औपनिषदिकं वाक्यं नूनमेव समाजे शिक्षकाणां भूमिकां विवर्धयति। तत्रैव प्रशासनेनापि संस्कृतभाषायां निष्णातशिक्षकेभ्यः राष्ट्रीयशिक्षकपुरस्कारान् प्रदाय संस्कृतभाषा नूनमेव सम्प्रतिष्ठा। दृश्याङ्कनकारेण पूरणचन्द्रेण सह अहं सुनीलजोशी, DD न्यूज़, नवदिल्ली। विद्यार्जनाय तावत् अद्यत्वे पुरातनविद्याविधाभिः सहैव नवीनतमज्ञानप्रणालीनाम् उपयोगः नूनं दुग्धशर्करायोग इव प्रख्यापनीयः, न च तत्र कथञ्चिदपि सङ्कोचवृत्तिरुचिता। सत्यमेतत्। आसु च अभिनवप्रणालीषु सङ्गणकतन्त्रम् अनन्यसाधारणं। सङ्गणकविज्ञाने संस्कृतस्य भूयसीम् उपादेयतामेव ख्यापयति वरिष्ठः संस्कृतविद्वान् चन्द्रगुप्तवर्णेकर महोदयः। नमस्कारः दर्शकाः, वार्तावल्यां स्वागतमस्तु भवतां समेषां। त्रिज्याप्रभागान्तर्गतम् अद्य अस्माभिः सह संवादाय अत्र विराजते सङ्गणकविज्ञानक्षेत्रेण सह संस्कृतस्य उपयोगितायै कृतश्रमः विद्वान् डॉक्टर चन्द्रगुप्त श्रीधर वर्णेकरः। स्वागतमस्तु वर्णेकर महोदय। धन्यवादः मंगला भगिनी। मूलतः भवतः अध्ययनं विज्ञानक्षेत्रे सङ्गणकक्षेत्रे एव जातं। PhD पर्यन्तं तत्रैव तस्मिन्नेव विषये भवता विहितं सकलमपि अध्ययनं भवतः। तर्हि कथं भवान् संस्कृतभाषां प्रति आकृष्टः? मंगला भगिनी, तत्र कारणद्वयं वर्तते। आदौ तु मम संस्कृतेन सह बाल्यकालतः एव परिचयः आसीत्। मे पितृचरणाः संस्कृतस्य प्राध्यापकाः, विभागप्रमुखाः नागपुर विश्वविद्यालये। मम माता अपि सा संस्कृतमध्ये MA कृतवती, अतः अस्माकं गृहे संस्कृतमयं वातावरणम् आसीत्। ते वदन्ति स्म यत् किमपि भवान् अध्येतुम् इच्छति तत्सर्वं तत् करोतु, परन्तु यत् संस्कृतस्य संस्कारः मया दत्तमस्ति, दत्तः अस्ति, तस्य उपयोगिता भवतः क्षेत्रे भविष्यति इति अहं निश्चयेन वदामि इति तेषां विश्वासः आसीत्। तेनैव विश्वासेन अहं मम रुचिः आसीत्। तदा तु सङ्गणकविज्ञानं नासीत्, परन्तु अभियन्तृक्षेत्रे पुनश्च विज्ञानक्षेत्रे मम अधिका रुचिः आसीत्। अतः तत्र तस्मिन् विषये मम अध्ययनं जातं। PhD यदा अहं इण्डियन् इन्स्टिट्यूट् आफ् सैन्स् मध्ये आसन्, तदा तत्र प्रथमतः सङ्गणकविज्ञाने संस्कृतरचनानां किं नाम उपयोगिता इत्यस्मिन् विषये मया ज्ञातम्। आदौ तु यत् सङ्गणकविज्ञाने अल्गोरिदम् इति एकः विषयः अस्ति। अल्गोरिदम् नाम, अल्गोरिदम् इति शब्दः व्यक्तिविशेषस्य नाम। बगदाद् समीपे अल्-ख्वारिज़्मी इति एकः, सः न तु गणितज्ञः परन्तु सः व्यापारी आसीत्। तेन ज्ञातं यत् भारतीयसङ्ख्यापद्धतिः कथम् अस्ति, तत्र स्थानमानसङ्ख्यापद्धतिः अस्ति, परन्तु या संख्यापद्धतिः रोमन् इत्यादिकं संख्यापद्धतिः, रोमन् नम्बर् सिस्टम्, सा स्थानमान अनुसारं न चलति, अतः तत्र गणितव्यवहाराः न भवन्ति। एवं? हाँ, गणितव्यवहारः न परन्तु अस्मिन् भारतीयसङ्ख्यापद्धतिम् उपयुज्य सङ्ख्याव्यवहारः कर्तुं शक्यते। यदि रोमन् सङ्ख्यापद्धत्यां 8 इति लिख्यते, तस्य योगः न सम्भवति। संयोगश्चान्तरं भागो गुणो वर्गो घनस्तथा द्वे मूले चेति सामान्यम् अष्टाङ्गं गणितमपि तत्र बगदादे 8मे शताब्दे तस्य ज्ञानं नासीत्।
तदा तेन ज्ञातम् अनन्तरम् एकं पुस्तकं लिखितं सर्वेषां कृते, सर्वेषां सौकर्यार्थं कृते, तत् अरबिक् भाषायां लिखितं, मुकाबला ए हिन्दसा इति तस्य मुकाबला ए हिन्दसा इति नाम। तस्य प्रचारः सर्वत्र समभवत्। अनन्तरं तस्य यूरोप् मध्ये अपि अनुवादरूपेण प्रचारः जातः। तस्य शब्दशः अनुवाद मुकाबला कैल्कुलेशन्स् वित् हिन्दू न्यूमरल्स् इति एतादृशः अनुवादः। तर्हि सा पद्धत्याः कस्य पद्धति हूस् मेथड्स् अल् ख्वारिज्मीस् मेथड्स् इति बृहत् शब्दस्य सङ्कोचीकरणं जातम् अल्गोरिदम् इति शब्देन। संस्कृते अल्गोरिदम् इत्यस्य कृते विविधाः शब्दाः सन्ति। रीतिश्च पद्धतिः पाठी प्रक्रिया गणितं विधि मार्गो विधानं सोपानः सरणी सूत्रमेव च इति एतादृशाः शब्दाः अल्गोरिदम् इत्यस्य कृते वर्तन्ते। सम्प्रति विज्ञानयुगं वर्तते इति कथ्यते। यतोहि विज्ञानतन्त्रैः विकसितानां विविधानां यन्त्रोपकरणसाधनानां प्रयोगः अस्माकं जीवने पदे पदे भवति। अत्र विद्युद्दीपः वर्तते, व्यजनानि सन्ति इति एतादृशानां ध्वनिवर्धकः इति एतादृशानां विज्ञानोपकरणानां मालिका प्रायः 250 वर्षपूर्वं प्राधान्येन पाश्चात्येषु देशेषु विकसिता। अद्य यावत् तस्य विकासः देशविदेशेषु सर्वत्र प्रवर्तते। अस्यां विज्ञानोपकरणमालिकायाम् एकं नवविकसितपुष्परूपेण विलसति, तत् आधुनिकं सङ्गणकयन्त्रम्। अस्य उपकरणस्य वैशिष्ट्यं किं नाम, सङ्गणकविज्ञाने प्रथमतः एव कंप्यूटर लैंग्वेज, प्रोग्रामिंग लैंग्वेज, नेचुरल लैंग्वेज प्रोसेसिंग, टेक्स्ट प्रोसेसिंग, स्पीच प्रोसेसिंग, फोनेटिक इनपुट, ट्रांसलेशन, मशीन ट्रांसलेशन इति एतादृशी भाषा विज्ञान चर्चा वैज्ञानिकैः एव प्रारब्धा। यत्र कुत्रापि तादृशं शास्त्रीयं भाषा वैज्ञानिकं चिन्तनं प्रवर्तते, तत्र अस्माकं भारतीयानां विज्ञानतन्त्रतः शुद्धायाः व्याकरण पाणिनि व्याकरण सुनियमबद्धायाः संस्कृतभाषायाः चिन्तनम् अनिवार्यम् इति एव प्रकारेण तत्र सङ्गणकविज्ञाने संस्कृतरचनानाम् उपयुक्तता मया ज्ञाता। अस्माभिस्तु बहुवारं श्रुतमस्ति यत् संस्कृतम् उपयोगी अस्ति सङ्गणकविज्ञानकृते, परन्तु कथं तत् उपयोज्यम् इति नैव सामान्यतः ज्ञायते लोकैः। सङ्गणके आदौ तु केवलं टङ्कनमाध्यमेन लिखितमाध्यमेन अधुना फोनेटिक् इन्पुट् इति एतादृशी, तत्र फोनेटिक् इन्पुट् यत्र फोनेटिक् इन्पुट् अपेक्षते तत्र यथा उच्चारणं लेखनं भवतु, यथोच्चारणं लेखनं, यथा अशोकः इति शब्दस्य अ इत्यस्य कृते वर्णः वर्तते, शो इत्यस्य कृते शो वर्णः। यदि अहम् अशोक वदामि परन्तु तत्र गणकस्य गणपटले ASHOK इति अपेक्षते, तर्हि तत्र अन्तरं वर्तते। फोनेटिक् ट्रान्स्क्रिप्शन् इति अन्तरं न्यूनतमं भवतु, संस्कृते तादृशं न्यूनतमम् अन्तरम् अस्ति। यथोच्चारणं लेखनं, संस्कृतभाषायाः व्याकरणं प्रायः गणितसदृशमस्ति। प्रायशः उच्यते यत् सङ्गणकीय प्रयोगार्थं साफ्ट्वेर् इति तन्त्रांशः उत वा कथमिदं संस्कृतेन वर्णनीयं नाहं जाने, परन्तु तत् अत्यावश्यकमस्ति। तत् कथं संस्कृतभाषया सम्भवम्? आदौ तु एतद् उपकरणं सङ्गणक उपकरणं भागद्वये विभाजितं वर्तते। एकः दृश्यः यन्त्रभागः तत्तु आधुनिकः नूतनैः वैज्ञानिकैः तन्त्रैः निर्मितः अस्ति, परन्तु तदेव हार्ड्वेर् इति आङ्ग्लभाषायां वर्तते। अन्यः अदृश्योऽपि भागः नाम अस्य उपकरणस्य कृते या सञ्चालनपद्धतिः अपेक्षते, सा सञ्चालनपद्धतिः महत्त्वं भजते। सा सञ्चालनपद्धतिः नाम साफ्ट्वेर् एवं गणक्रमः, कथं गणनं भवतु अनेन। एतद् उपकरणं केवलं गणनं जानाति, न तत्र यथा अस्माकं लेखनम् इत्यादिकम् अस्ति, यथा देवनागरी लेखनम् इत्यादि, तत्सर्वं गणितमाध्यमेन प्रचलति। तत्र नाम तत्र संख्यात्मकः व्यवहारः, प्रत्येकं वर्णस्य कृते संख्या, प्रत्येकम् अङ्कस्य कृते संख्या, तद् बाइनरी संख्या। तत्र यत् अदृश्यः भागः, सः अदृश्यः भागः अल्गोरिदम् मध्ये, अल्गोरिदम् इत्यस्य तस्य कृते अल्गोरिदम् अपेक्षन्ते। बहूनि संस्कृत अल्गोरिदम् इति सङ्ग्रहः वर्तते, बहूनि सन्ति। वर्णेकर महोदय, अतीव रोचकः सिद्धः अयं संवादः।
वार्तावलीपक्षतः हार्दिकान् साधुवादान् व्याहरामि। धन्यवादाः मङ्गला भगिनी। सङ्गणकविज्ञानमेव केवलं भाषाम् उपयुज्यति इत्येतत्तु नूनम् अनभिज्ञातमस्ति जनसामान्याय। शिक्षा महत्वोपेते अस्मिन् अङ्के संस्कृतभाषा जिज्ञासुभ्यः कोऽस्ति अद्यतनः शिक्षणविषयः? तत्र हि प्रस्तूयते नितान्तसरलशैल्यां तृतीया विभक्तिप्रयोगशिक्षणं डॉक्टर जीतरामभट्टमहोदयेन। नमस्कारः। अद्य पुनः वार्तावल्याः संस्कृतशिक्षणक्रमे भवतीनां च हार्दं स्वागतं। प्रथमं तावत् पुनरभ्यासः। मम निवासः दिल्लीनगरे अस्ति। भवतां निवासः कुत्र अस्ति? अस्माकं निवासः दिल्लीनगरे अस्ति। पुष्पे सुगन्धः अस्ति। कस्मिन् सुगन्धः अस्ति? पुष्पे सुगन्धः अस्ति। पुष्पेण माला विभाति। अहं चषकेन जलं पिबामि। अहं मुखेन फलं खादामि। क्रीडतु। छात्रा कन्दुकेन क्रीडन्ति। छात्रा केन क्रीडन्ति? अहं प्रोञ्छनेन प्रोच्छामि। अहं प्रोञ्छनं। दीपांशुः मालया विभाति। दीपांशुः मालया विभाति। एषः दण्डः। अहं दण्डेन सूचयामि। अहं केन सूचयामि? अहं दण्डेन सूचयामि। घटी कया समयं ज्ञापयति? घटी सूचिकया समयं ज्ञापयति। अहं नासिकया जिघ्रामि। अहं नासिकया जिघ्रामि। जिघ्रतु। एषा नासिकया जिघ्रति। कया जिघ्रति? नासिकया जिघ्रति। बहु सम्यक्। अहं कर्णेन शृणोमि। अहं कर्णेन शृणोमि। अहं लेखन्या लिखामि। लेखन्या। बहु सम्यक्। अहं कया लिखामि? अहं लेखन्या लिखामि। भवान् लेखन्या लिखति। अहं लेखन्या लिखामि। भवान् लेखन्या लिखति। एवमेव प्राची प्राच्या। प्राची प्राच्या। नदी नद्या। बालिकया। बालिकया। प्रद्युम्नेन। शेखरेण। मयङ्केन। एषा शिक्षिका। एषा शिक्षिका। भवती यत्र आगच्छतु। शिक्षिकया सह छात्राः। शिक्षिकया सह छात्राः। अहं शिक्षकः। शिक्षकेन सह छात्राः। शिक्षकेन सह छात्राः। दण्डेन सह जवनिका। दण्डेन सह यवनिका। अहं पुस्तकेन संस्कृतं पठामि। अहं केन संस्कृतं पठामि? भवान् पुस्तकेन संस्कृतं पठाति। बहु सम्यक्। एवमेव सहयोगेऽपि तृतीया भवति। यथा दण्डेन सह, जनन्या सह, प्राच्या सह, छात्रेण सह, छात्रया सह, विद्यया सह, लतया सह। वृक्षेण सह लता अस्ति। वृक्षेण सह लता अस्ति। लतया सह वृक्षः अस्ति। लतया सह वृक्षः अस्ति। सम्प्रति एकं गीतं। सूर्येण पृथिवी विभाति। सूर्येण पृथिवी विभाति। पृथिव्या च प्रकृतिः विभाति। पृथिव्या च प्रकृतिः विभाति। प्रकृत्याः जीवः विभाति। प्रकृत्याः जीवः विभाति। जीवेन सृष्टिः विभाति। जीवेन सृष्टिः विभाति। लतया च पुष्पं विभाति। लतया च पुष्पं विभाति। पुष्पेण माला विभाति। पुष्पेण माला विभाति। गुरुणा च शिष्यः विभाति। गुरुणा च शिष्यः विभाति। शिष्येण शिक्षा विभाति। शिष्येण शिक्षा विभाति। सूर्येण पृथिवी विभाति। सूर्येण पृथिवी विभाति। बहु सम्यक्, समीचीनम्। अधुना सम्पन्ना कक्षा। आगामि सप्ताहे पुनः समागमिष्यामः। तावत्पर्यन्तं नमस्कारः। साम्प्रतं सम्प्राप्ता वयं प्राप्तावसरं परिधिं प्रति स्वीयामलवृत्त्या बिमलरॉय नामधेयेन चलच्चित्रजगतो धुरीणेन सामाजिकविषयान् अधिकृत्य नैकानि चलच्चित्राणि निर्देशितानि।
न हि त्वं मां विस्मारयितुं क्षमसे इति उपप्रभागे प्रथित यशसे तस्मै एव प्रदीयते अद्य भावपूर्णश्रद्धाञ्जलिः। नहि त्वं मां विस्मारयितुं क्षमसे। विंशशताब्दस्य पूर्वार्धे भारतीय चलचित्र जगते नवप्रकल्पना प्रदायको वर्तते कश्चन चलचित्रनिर्देशकः, येन हि समाजस्थाः अव्यवस्थाः स्वीय चलचित्रैः लोकसमक्षं प्रकाशिताः। यथार्थवाद समाजवादयोः प्रयोक्ता एषः न हि अन्यः अपितु बिमल रॉयः एव। दिल तड़प तड़प के कह रहा है आ भी जा, तू हमसे आँख ना चुरा तुझे। बिमल रॉयः तद् व्यक्तिमत्वं येन हि सामाजिक विषयान् अंगीकृत्य यथार्थ व्यावसायिक चलचित्र विधानां संहतिपूर्वकं प्रगतिशील चलचित्राणाम् आधारभूमिः व्यवस्थिता। जमीन चले जाने पर ही तो किसान का सत्यानाश हो जाता है हजूर। ये मजाल, इतनी जुर्रत। जिंदगी में 50 रुपए भी कभी एक साथ नहीं लगे, 235 रुपए में कहां से जुटाऊंगा। मध्यम निर्धन वर्गीय समस्यानां चलचित्र माध्यम द्वारा विहिता तदीया प्रस्तुतिः नूनं वैश्विक स्तरे असाधारणी प्रख्यायते। समाजस्यैव प्रतिबिम्बम् उपस्थाप्य समस्यानां समाधान संसूचनं हि बिमल रॉयस्य चलचित्राणाम् अनन्य वैशिष्ट्यम्। चलचित्राणां सर्वोत्कृष्ट निर्देशनार्थं 7 वारं फिल्म फेयर सम्मान भाजकः बिमल रॉयः अधुनावधि अद्वितीयोऽस्ति। अब के बरस भेज भैया को बाबुल, सावन ने ली जो बुलाए रे। 2 बीघा जमीन, परिणीता, बंदिनी, सुजाता समानि उत्तमोत्तम चलचित्राणि तदीय कौशलस्य प्रतीकभूतानि। मेरे साजन है उस पार, मैं मन मार तू इस पार, ओ मेरे माझे अब की बार, ले चल पार ले चल पार, मेरे साजन है उस पार। नायिका प्रधान चलचित्राणां निर्माणाय ख्यातनामासीत् बिमल रॉयः। चढ़ गयो पापी बिछुआ, चढ़ गयो पापी बिछुआ, हरे मर गई कोई उतारो बिछुआ, हरे मर गई कोई उतारो बिछुआ। राज कपूर समाः सिद्ध हस्त चलचित्र निर्मातारोपि बिमल रॉयस्य गुणलुब्धाः आसन्। कौन कमबख्त है जो बर्दाश्त करने के लिए पीता है? मैं तो पीता हूं कि बस सांस ले सकूं। तदीय चलचित्रवर्तिनी मौनावस्था निरन्तरमेव चलचित्रानुरागिणां कृते आवाहनकरी सेत्स्यति। जाने वाले हो सके तो लौट के आना। नहीं त्वं मां विस्मारयितुं क्षमसे। अये न हि त्वं स्पर्धागीतमपि विस्मारयितुं क्षमसे। वो है जरा खफा खफा तो नैन यूं चुराए हैं कि हो दर्शकाः गीतस्यास्य गेयतानुकूलमौलिकानुवादप्रेषणाय अन्तिमावधिरस्ति सेप्टेम्बर् मासस्य 12 दिनाङ्कः। निर्णयघोषणं च तदनु 17 दिनाङ्के विधास्यते। विद्या वैविध्य विवेचनी अद्यतनी वार्तावली सम्प्रति समाप्यते। विद्यानिधेः श्री गणेशस्य विनम्राराधनपूर्वकम्। मूलतः मराठी भाषोपनिबद्धमिदम् आरती इति प्रार्थनागीतमिदं राजेन्द्र भावे वर्येण संस्कृतेन अनूदितमस्ति। विघ्नहरोऽयं विघ्नहर्ता निर्विघ्नं करोतु निःशेषमपि विश्वम् इत्येवं सम्प्रार्थ्य प्रयामो वयं पुनर्मेलनाय। शुभं भवतु। सुखकर्ता दुःखहर्ता वार्ता विघ्नानाम् अवशिष्टानां पूर्णं प्रेम यत्कृपया सर्वाङ्गे सुन्दरं सिन्दूरलेपनं कण्ठे विलसेन्माला मुक्ताफलानां
पीताम्बरधरमण्डितमुकुटः शिरसि शोभते अनुरणतः नूपुरौ किङ्किण्योपदयो जय देव जय मङ्गलमूर्ते दर्शनमात्रं मनोकामान् पूरये जय देव लम्बोदर पीताम्बर फणिवर संबद्ध सरला शुण्डावक्रतुण्डत्रिनयन दासो रामस्य त्वां सदनं प्रतिष्ठे